सम्प्राप्तो मधुरां दिनार्धविगमे तत्रान्तरस्मिन् वसन्नारमे विहिताशनः सखिजनैर्यादः परिमीक्षितुं प्रापो राजपथं चिरश्रुतिधृतव्यालोककौतूहल स्त्रीपुंसोद्यतगण्यपुण्यनिगलैराकृष्यमाणो नु किम् त्वत्पादद्युतिवत्सरागसुभगास्त्वन्मूर्तिवत् योषितः सम्प्राप्ता विलसत्पयोधररुचो लोलभवद्दृष्टिवत् हरिण्यस्त्वदूरस्थलीवदयिते मन्दस्मितप्रौढिवन्नैर्मल्योल्लसिताः कचौघरुजिवद्राजत् कलापाश्रिताः तासामाकलयन्न पाङ्गवलनैर्मोदम् प्रहर्षाद्भुत व्यालोलेषु जनेषु तत्र रजगं कञ्चित्पटीं प्रार्थयन् कस्ते दास्यति राजकीयवसनं याहिति तेनोदितः सद्यस्तस्य करेण शीशमहृथाः सोऽप्यापपुण्यां गतिम् भूयो वायकमेकमायतमतिं तोषेण वेषोचितं दाश्वासं स्वपदं निनेथ सुकृतं को वेद जीवात्मनां मालापि स्तबकैस्तवैरपि पुनर्मालाकृता मानितो भक्तिं तेन वृतां दिदेशिथ परां लक्ष्मीं च लक्ष्मीपते कुब्जामब्जविलोचनां पथि पुनर्दृष्टाङ्गरागे तया दत्ते साधु किलाङ्गरागमददास्तस्या महान्तं हृदि चित्तस्तामृजुतामध प्रथयितुं गात्रेऽपि तस्याः स्फुटं गृह्णन् मञ्जुकरेण तामुदनयस्तावज्जगत्सुन्दरीम् तावन्निश्चितवैभवास्तव विभो नात्यन्तपापजना यत्किञ्चिदद्दते स्म शक्त्यनुगुणं ताम्बूलमाल्यादिकं कृष्णानकुसुमादि किञ्जन तदा मार्गे निबद्धाञ्जलिर्नादिष्टं बतः यतोऽद्य विपुलमार्तिं व्रजामि प्रभो येष्यामीति विमुक्तयापि भगवन्नाले पदात्र्यात् तया दूरात् कातरया निरीक्षितगतिस्त्वं प्राविशो गोपुरम् आघोषानुमितत्वदागममहाहर्षोल्ललदेवकी वक्षोजप्रकलत्पयोरसमिषात् त्वत्कीर्तिरन्तर्गता आविष्टो नगरीं महोत्सववतीं कोदण्डशालां व्रजन् माधुर्येणनु तेजसानु पुरुषैर्दूरेण दत्तान्तरः स्रग्भिर्भूषितमर्चितं वरधनुर्मामेति वादात्पुरः प्रागृह्णाः समरोपयः किल समाक्राक्षीरभाङ्क्षीरपि श्वकंसक्षपणोत्सवस्य पुरतः प्रारम्भतुर्योपमश्चापध्वंसमहाध्वनिस्तव विभो देवानरोमाञ्जयत् कंसस्यापि च वेपधुस्तदुतितः कोदण्डखण्डद्वयी चण्डाभ्याहतरक्षि पूरुषरवैरुत् कूलितो भूत्वया
शिष्टैर्दुष्टजनैश्च दुष्टमहिमा प्रीत्या च भीत्या ततः संवश्यन् पुरसम्पदं प्रविचरन् सायं गतो वाटिकां श्रीदाम्ना सह राधिका विरहजं खेदन् वदन् प्रस्वप आनन्दन्नवतारकार्यघटनाद्वातेश संरक्ष माम्।